सुप्रभातं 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 भगवतः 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 परस्य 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 ब्रह्मणो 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 विभोः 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 सुप्रभातं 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 मदार्याणां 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 सर्वेषां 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 प्राणिनामपि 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 पुल्लिङ्ग् सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि पुल्लैन् इन् राग सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि फुल् श्लोक सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि सुप्रभातं भगवतः परस्य ब्रह्मणो विभोः सुप्रभातं मदार्याणां सर्वेषां प्राणिनामपि